श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः जय जयशङ्कर हर हर शङ्कर शारदे पाहि मां शङ्करारक्ष मां श्रीसङ्कटनाशकगणेशस्तोत्रम् ओ... श्रीसङ्कटनाशकगणेशस्तोत्रं नारद उवाच प्रणम्यशिरसादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं च विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं फालचन्द्रञ्च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्याम् लभते धनं पुत्रार्धी लभते पुत्रान् मोक्षार्धी लभते गतिं गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्रीमात्रे नमः